ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि। ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। अध शुक्लयजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं पञ्चमब्राह्मणं मधुब्राह्मणम्। ओं नमः परमऋषिभ्यो नमः परमऋषिभ्यो नमः परमऋषिभ्यः। इयं पृथिवी सर्वेषां भूतानां मधु अस्यै पृथिव्यै सर्वाणि भूतानि मधु यच्चायम् अस्यां पृथिव्यां तेजोमयो अमृतमयः पुरुषः यच्चायम् अध्यात्मं शारीर तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। इमा आपः सर्वेषां भूतानां मधु अस्याम् अपां सर्वाणि भूतानि मधु यच्चायम् अक्ष्वाप्सुः तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं रैतसः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। अयमग्निः सर्वेषां भूतानां मधु अस्य अग्ने सर्वाणि भूतानि मधु यच्चायमस्मिन् अग्नौ तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं वाक्मयः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। अयं वायुः सर्वेषां भूतानां मधु अस्य वायोः सर्वाणि भूतानि मधु यच्चायम् अस्मिन् वायौ तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं प्राणः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। अयमादित्यः सर्वेषां भूतानां मधु अस्य आदित्यस्य सर्वाणि भूतानि मधु यच्चायमस्मिन् आदित्ये तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं चाक्षुषः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। इमा दिशः सर्वेषां भूतानां मधु अस्य दिश सर्वाणि भूतानि मधु यच्चायम् आसु दिक्षुः तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं श्रौत्रः प्रादिसृक्तः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। अयं चन्द्रः सर्वेषां भूतानां मधु अस्य चन्द्रस्य सर्वाणि भूतानि मधु यच्चायमस्मिन् चन्द्रे तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं मानसः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम्। इयं विद्युतः सर्वेषां भूतानां मधु अस्यै
विद्युतः सर्वाणि भूतानि मधु यच्चायम् अस्यां विद्युति तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं तैजसः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् अयं स्ननयिज्ञुः सर्वेषां भूतानां मधु अस्य स्ननयिज्ञोः सर्वाणि भूतानि मधु यच्चायमस्मिन् स्ननयिज्ञौ तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं शाब्दः सौवरः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् अयम् आकाशः सर्वेषां भूतानां मधु अस्य आकाशस्य सर्वाणि भूतानि मधु यच्चायमस्मिन् आकाशे तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं हृद्याकाशः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् अयं धर्मः सर्वेषां भूतानां मधु अस्य धर्मस्य सर्वाणि भूतानि मधु यच्चायम् अस्मिन् धर्मे तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं धर्मः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् इदं सत्यं सर्वेषां भूतानां मधु अस्य सत्यस्य सर्वाणि भूतानि मधु यच्चायमस्मिन् सत्ये तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं सात्यः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् इदं मानुषं सर्वेषां भूतानां मधु अस्य मानुषस्य सर्वाणि भूतानि मधु यच्चायम् अस्मिन् मानुषे तेजोमयो अमृतमयः पुरुषः यच्चायमध्यात्मं मानुषः तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् अयम् आत्मा सर्वेषां भूतानां मधु अस्य आत्मनः सर्वाणि भूतानि मधु यच्चायम् अस्मिन् आत्मनि तेजोमयो अमृतमयः पुरुषः यच्चायम् आत्मा तेजोमयो अमृतमयः पुरुषः अयमेव सः योऽयमात्मा इदममृतम् इदं ब्रह्म इदं सर्वम् स वा अयम् आत्मा सर्वेषां भूतानाम् अधिपतिः सर्वेषां भूतानां राजा तत् यथा रथनाभौ च रथनेमौ च अराः सर्वे समर्पिताः एवम् एव अस्मिन् आत्मनि सर्वाणि भूतानि सर्वे देवाः सर्वे लोकाः सर्वे प्राणाः सर्व एत आत्मनः समर्पिताः इदं वै तन्मधु दद्यन् आधर्वणः अशुभ्याम् उवाच तदेतत् ऋषिः पश्यन् अवोचत् तद्वां नरा सनये दंस उग्रम् आविष्कृणोमि तन्यदुर्न वृष्टिं दद्यङ्घा यन्मध्वा अधर्वणो वाम अश्वस्य शीर्ष्णा प्र यदिदम् उवाच इति इदं वै तन्मधु दद्यन् आधर्वणः अश्वभ्यामुवाच तदेतत् ऋषिः पश्यन् अवोचत् आधर्वणाय अश्विनौ ददीजे अश्वं शिरः प्रत्येरयतं
सवां मधुं प्रवोचद् हृतायन् त्वांष्ट्रं यद् दस्रौ वाम् अपि कक्ष्यं वा इति इदं वै तन्मधु दद्यङ् आधर्वणः अश्विभ्यामुवाच तदेतत् ऋषिः पश्यन् अवोचत् पुरच्चक्रे द्विपदः पुरच्चक्रे चतुष्पदः पुरः स पक्षीं भूत्वा पुरः पुरुषः आविशत् इति स वा अयं पुरुषः सर्वासु पूर्षु पुरीषयः न एनेन किञ्चन अनावृतं न एनेन किञ्चन असंवृतम् इदं वै तन्मधुः दद्यङ्गाधर्वणः अश्विभ्यामुवाच तदेतत् ऋषिः पश्यन् अवोचत् रूपं रूपं प्रतिरूपो बभूव तदस्य रूपं प्रतिचक्षणायाम् इन्द्रो मायाभिः पुरुरूपय्यते युक्ता हि अस्य हरयः शदा दश इति अयं वै हरयः अयं वै दशस सहस्राणि बहूनि च अनन्तानि च तदेतत् ब्रह्मा अपूर्वम् अनपरम् अनन्तरम् अबाह्यम् अयमात्मा ब्रह्मा सर्व अनुभूः इति अनुशासनम् ओम नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः पंचम ब्राह्मणं मधुब्राह्मणं समाप्तम्। ओम शांति शांति शांति। हरि ओम तत्सत्।